ॐ क्रं क्रीं क्रौं सः भौमये नमः। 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 ॐ क्रं क्रीं क्रौं सः भौमये नमः।
ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः। ॐ क्रं क्रीं क्रौं सः भौमये नमः।
ॐ क्रं क्रीं क्रौं सः भौमये नमः।